यस्य मित्रेण सम्भाषा यस्य मित्रेण संस्थितिः मित्रेण सह यो भुङ्क्ते ततो नास्तीह पुण्यवान्। अन्वयः। यस्य मित्रेण सम्भाषा यस्य मित्रेण संस्थितिः यः मित्रेण सह भुङ्क्ते ततः पुण्यवान् इह नास्ति। आशयः। यः सुहृज्जनेन सह सम्भाषणं करोति तेन सह वर्तते तेन सह भुङ्क्ते च तस्मात् पुरुषात् अन्यः कोऽपि पुण्यवान् अस्मिन् लोके नास्ति। पदच्छेदः। ततो नास्तीह ततः अधिकं न अधिकम् अस्ति अधिकम् इह।